प्रणम्यं शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यम् आयुक्कामार्थसिद्धये। प्रथमवक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णतथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशनामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयं तस्यं सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपते स्तोत्रं षटम्भिर्मासे फलं लभेतं संवत्सरेण सिद्धिं च नात्र लभते नात्र संशयः। अष्टभ्यो ब्राह्मणैश्च लिखित्वा ये समर्पयेत् स तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।